आश्यानं प्राप्नोति। तत्र तत्तद् द्वन्द्व इन्द्रियाणां द्वन्द्वं नाम द्वन्द्वेभ्यः ज्ञानकर्मात्मकात् द्वन्द्वात् सर्वेषाम् एतेषां दशेन्द्रियाणाम् आविर्भावः भवति। संकल्पैश्च संरम्भः प्राणा पञ्चविधास्तथा मनसोऽहङ्कृतेर्बुद्धिर्जायन्ते पूर्वमेव इति यः अस्माभिः। तो अनेन सृष्टिक्रमेण मनूनां सर्व अवयवपूर्णता भवति। एवं सम्पूर्ण सर्वाङ्गाः प्राणापानादिसंयुताः सर्वेन्द्रिययुतास्तत्र देहिनो मनवो मुने। हे मुनिः, हे नारद, सर्वाणि इंद्रियाणि युता ते प्राणापानादिवता अर्थात ये जीवन्तः मनवः ये पुरा व्याकृतावस्थायाम् आसन् ते ततः स्थौल्यं मूर्ताः भवन्ति, देहवन्तः जायन्ते। सृष्टिप्रलयकालयोः इति तु आसीत्। सर्वो अस्य पुरापि एकवारं वर्णनम् आगतं, पुनः तस्य उत्तरं दीयते, तस्य समाधानं क्रियते। यो यादृगवर्णितः पूर्वं कालस्तत्प्रतिसञ्चरे सर्गे स एव विज्ञेयो वैष्णवैः तत्त्वचिन्तकैः। पुरा यत् प्रोक्तं यत् कालसङ्कर्षणः भगवान् सङ्कर्षण इदानीं सृष्टिः प्रविलीयते, तदनन्तरं ततः अनन्तरं यदानीं सृष्टिर्भवति तस्य अन्तराले कालः केन रूपेण तिष्ठति, तत् लवादि युगपर्यन्तानां कालस्य निरूपणं कृतम् आसीत्। तृतीये चतुर्थे वाध्याये विद्या विपरिणामोऽयं सप्तधा वीक्षया हरे महाभूतानि तान्याहुर्विभागान् सप्तधा मुनेः। तस्य मनोः मनवोऽपि वज्यन्ते सुदर्शन समीरिताः युगशो युगशः पूर्वं पश्चात् पुंस्त्रीविभेदतः। युगशो युगशः इत्यनेन एकस्तु युगशः। युगशः नाम तत्र कृतादि युग मनोः मन्वन्तरे युगशः युगलं मनूनाम् अष्ट चतुर्मनूनां युगलं यत् पुरा प्रोक्तं तद्रूपेण पूर्वं पश्चात् स्त्री पुंस्त्री विभेदतः। पश्चात् मनुष्यतुरूपा इत्यादि भेदः जायते। स्वयमागत विज्ञानाः सर्वज्ञा सर्वदर्शिनः आत्मन्यध्यक्षमीशानम् अनिरुद्धं दधत्यथा। स्वयं आगत विज्ञानाः ये जन्मना एव प्रतिभात देवादिवत् यथा देवाः जन्मना प्रतिभात वेदार्थाः भवन्ति। देवेभ्यः ये गुरुकुलवास अध्ययनादि पूर्वकं वेदाध्ययनं न भवति। शुद्ध सत्व प्रधानत्वात् देवतानां तद्वत् यापि मनूनामपि ते स्वयमागत विज्ञानाः सर्वज्ञाः सर्वदर्शिनः आत्मनि अध्यक्षम ईशानम अनिरुद्धम दधत्यथा। आत्मनः अध्यक्षम ईशानम अनुरुद्धम दधति ते धारयन्ति। आवाहनादि विधौ मनुगर्भो ततो हि अध्यक्षवन्तस्ते तत्संकल्पेन चोदिताः। अनिरुद्धेन अधिष्ठिताः ते अनिरुद्धस्य संकल्पेन प्रेरिता गर्भान् आधत्ते स्त्रीषु मनवस्ते शतं शतं। तस्य वर्णनं बृहदारण्यकेऽपि आगच्छति। ब्राह्मण क्षत्रिय वैश्या शूद्राश्चेति चतुर्विधाः मानवा मनुयोषिभ्यः जायन्ते द्वन्द्वलक्षणाः। एतावता मानसी सृष्टिः आसीत्। तदनन्तरं इदानीं ते तेषां यत् स्त्रीपुं विभागः इदानीं जायते, तदनन्तरं भवति ब्राह्मणादिवर्णानाम् उत्पत्तिः। मनवस्ते शतं शतं प्रति मन्वन्तरे शतं शतं यद्वा गर्भान् आदत्ते स्त्रीषु मनवस्ते शतं शतम् इति अनन्तपदव यावत् मनुः यावत् ते प्राणिनः सन्ति तावत् रूपं धारयति शतरूपा वा तेषां
तेषां स्त्री स्त्री इत्यादीनां रूपं धारयति, एवं सर्वा सृष्टिः उत्पद्यते। किन्तु अत्र मानवा मनुयोषिद्भ्यो जायन्ते द्वन्द्वलक्षणाः। अत्र केवलं मानवी सृष्टिः। उपनिषत्सु तु सर्वविधा मनुः सर्वान् यत्किमपि प्राणिजातं तद्रूपम् आधत्ते, तेषु स्त्रीपुंविभागम् उत्पाद्य प्रजननादिकं करोति। अत्र मानवा मनुयोषिद्भ्यो जायन्ते द्वन्द्वलक्षणाः। मनुयोषिभ्यः शतरूपा प्रभृतिभ्यः इत्यादिभ्यः मनुना द्वन्द्वलक्षणाः ब्राह्मणा क्षत्रिया वैश्या शूद्रा चतुर्विधाः आदौ एव जायन्ते। तदुत्पन्नानां मनभिः संस्कृतास्तेषु स्वासु पत्नीषु मानवाः जनयन्ति बहून् पुत्रास्तेषु मानवाः। मनुभिः संस्कृताः, मनुः तेषां संस्कारं करोति। यतो हि मनुः प्रजापतिः स गर्भान् आदत्ते, स तु जन्मना एव स्वयम् आगतविज्ञानः सर्वज्ञः सर्वदर्शिनः मनुः तेन किं क्रियते, तेन संस्क्रियते। मनुभिः संस्कृताः ते तु स्वासु पत्नीषु मानवाः, तस्य सन्ततिः बहून् पुत्रान् जनयन्ति। तेषां गोत्राण्यनेकानि यैरिदं सकलं ततं चातुर्वर्ण्यमया ये ते भगवत्कर्मकारिणः। ये मनुष्याणां गोत्राणि अनेकानि सन्ति। यत् मनोः अनन्तरं अत्र याचितमण्डनन्यायेन श्रीमद्भागवतोक्त यद्वा विष्णुपुराणोक्त आख्यानात् ततः ये आदेयं कि सप्तर्षयः अपि येषु केचन चिरञ्जीविनः ऋषयः अपि भवन्ति, ते भवन्ति गोत्रप्रवर्तकाः। तो ये मनुभिः ये संस्कृताः ते मानवगोत्रोत्पन्नाः। तेषां गोत्राणि अनेकानि यैरिदं सकलं जगत्। तेषां बहूनां पुत्राणां चातुर्वर्ण्यमया एते भगवत्कर्मकारिणः। सर्वेऽपि मानवाः चातुर्वर्ण्ये अन्तर्भूताः सन्ति। ये चातुर्वर्ण्ये नान्तर्भूताः तेषां मनोः अपत्यं नास्ति। यथा निषाद, फिरंग, पुलिंद, पुलकत इत्यादीनां कामधेनु इत्यस्मात् उत्पत्तिः पुराणेषु प्रसिद्धम्। तो तेषाम् उत्पत्तिक्रमः भिन्नं वर्तते। म्लेच्छा भवन्तु ये विशिष्टेन क्षत्रियाः विश्वामित्रेण शप्ताः ते म्लेच्छाः अभूवन्। तेषां मनुष्यत्वं तत्र मानवं तेषां मनोः अपत्यं ते न भवन्ति, अपत्यानि न भवन्ति। मनोरपत्यानि चातुर्वर्ण्यान्तर्भूता एव भवितव्या। तेषां ये कर्म कुर्वन्ति साधवः शतवार्षिकं विवेकज्ञानमासाद्य ते विशन्ति हरिं परम्। तेषाम् अर्थात ते ये चातुर्वर्ण्य संबंधी तत्तत् वर्णेषु तत्तत् आश्रमे यदि वर्णाः सति वर्णे आश्रमाः अपि सन्ति, तत्र ये कर्म कुर्वन्ति अर्थात विहितं पंचविधं कर्म कुर्वन्ति। कुर्वाण किं जिजीविषे एवं जिजीविषे शतं समाः एवं ते नान्यथेतोस्ति न कर्म लिप्यते नरे। कुर्वन्नेवेह कर्माणि जिजीविषेत शतगुं समाः। तद्वत् कर्म कुर्वन्ति, ते कर्मं कुर्वन्ति तेषु आश्रमेषु वर्णेषु ते शतवार्षिकं शतवर्षपर्यन्तं जिजीविषे शतं समाः विवेक ज्ञानमासाद्य तदनन्तरं ज्ञानोत्पत्तेः अनन्तरं ते भगवत्सायुज्यं प्राप्नुवन्ति। एतेषु ये कर्मनिष्ठाः तदनन्तरं भक्तिनिष्ठाः ज्ञानिनश्च भवन्ति, ते विष्णुं परमात्मानं प्राप्नुवन्ति। ये एवं विधा न सन्ति ते मानवम् आवर्तन्ते। युगादि युग निर्हासाद् ये कर्मान्तरकारिणः फलाभिध्यायिनो यान्ति तत्प्रसूतां गतिं तु ते। युगादि युग निर्हासात्, तत्र युगादि युग निर्हासात् इत्यत्र युग कृत इत्यादि युगानामेव प्रसंगः मन्ये अभिप्रेतमस्ति। निर्हासात् आद्ये कर्मान्तरकारिणा ये विहितं न कुर्वन्ति, अविहितं शस्त्रोपजीविनः जायन्ति,
कर्षणादिभिः ये जीविका उपार्ज्यते कर्षणादिभिः ते फलाभिध्यायिनो यान्ति फलाभिसन्धिरहितं कर्म कुर्वाणाः ते यान्ति तत्प्रसूतां गतिं तु ते कर्मभिः या गतिं प्रसूयते उत्पाद्यते तां गतिं प्राप्नुवन्ति यत्र यत् कपूयाचरणाः भवन्ति ये य इह अध्यासाः किं बृहदारण्यकश्रुतिः वर्तते अस्य हिंदी अनुवादः पठ्यते भवता युगाद युग युग के आदि में एवं युग के अंत में जो फलाभिसंधि फल प्राप्ति की इच्छा से अन्यान्य कर्म करते हैं वे पुनः विष्णु से उत्पन्न होकर पुनः संसार में लौट आते हैं। तेषां पुनः पुनः अवशमापद्यते में तत्र लिखितं तो युगादिकृत युग यत् कृतयुगादौ यत् ध्यानादिभिः ज्ञाननिष्ठा भवन्ति त्रेतादौ ते कर्मनिष्ठा यज्ञादौ निष्ठिता भवन्ति द्वापरे भक्ताः भवन्ति कलियुगे केवलं भक्तपरायणा भवन्ति नाम कीर्तनादिभिः ईश्वरप्रसादनं कुर्वन्ति ते हरिं विशन्ति तद्व्यतिरिक्ताः फलाभिसन्धिरहिताः सहिताः ये कर्म कुर्वन्ति तेषां जन्म मृत्यु चक्रं न विरमति या सा विद्या पुरा प्रोक्ता मनुर्भगवती मुने गर्भवत्येव सा देवान् नानागुण विभेदिता दैत्य नानावरक्षांसि गंधर्वोरग किन्नरान् इति नानाविधा योनिर्विष्णोः संकल्पजोदिता स्वसंकल्पेन सृजति ते चान्यास्तेऽपि चापरान् तो या सा विद्या पुरा प्रोक्ता मनुर्भगवती मुने भगवद्या पुरा षड्गुण्येषु विद्यापि गुणम् आसीत् या विद्या पुरा मनुगर्भवती या विद्या वर्तते सा गर्भवती एव सा देवान् स गर्भवती अर्थात स्वगर्भे सा विद्या अव्याकृत नाम्नी स्वगर्भे देवान् नानागुण विभेतान् देवान् दैत्य दानव राक्षसानि गर्भ उरग किन्नरान् नानाविधा योनिः ये विष्णोः संकल्पेन चोदिता प्रेरिता समुत्पादिताः तान् धारयति स्वसंकल्पेन सृजति ते चान्यास्तेऽपि चापरान् ये अत्र उल्लिखितान् अपरानपि योनीन् अव्यक्तगर्भे धारयन्ति मनुगर्भदशायां तु पितृदेवर्षि मानवाः इति सृष्टाः तथा तया शश्वत विद्यया ब्रह्मणा स्वयं मनुगर्भः यस्मिन् मनवः अव्याकृत गर्भे भवन्ति मनवः अव्यक्त गर्भे विद्या गौरी यवनी महत्तत्व पर्याय अव्याकृत महत्तत्व विद्या महत्तत्व पर्यायाः तो तस्मिन् महत्तत्वे दैत्य दानव रक्षांस इत्यादीनि नानाविधाः योनिः तत्र स्वसंकल्पेन सृजति मनुगर्भदशायां तु पितृदेवर्षि मानवा इति सृष्टा तया शश्वत विद्यया ब्रह्मणा स्वयं ब्रह्मणा विद्यया अर्थात महत्तत्वस्य महत्तत्वेन समष्टि बुद्धि रूपी महत्तत्वेन सर्वं ब्रह्मणा सर्वं सृज्यते कूटस्थो यः पुरा प्रोक्ता पुमान् व्योम्नः परादधः मनवो देवताद्याश्च तद्वत् तद्व्यष्ट इति रीताः द्व्यष्ट षोडश कूटस्थो या पुरा प्रोक्ता पुमान् व्योम्नः परादधः व्योम्नः व्योमात् व्योमतत्वात् परः परतरः यः पुरा कूटस्थति पदेन यः निर्दिष्टः मनवो देवताद्याश्च तद्व्यष्ट्यः तद्व्यष्टय तद्व्यष्टिः व्यष्टिः मनोः देवता तस्य व्यष्टिः तत्र समष्टि प्रतियोगी व्यष्टिः तद्व्यष्टयः इति रीता यस्य व्यष्टयः इत्यस्य हिंदी किं भवति व्यष्टि इति वर्तते नहीं कूटस्थया पुरायः कूटस्था प्रोक्ता हमने पहले व्योम से परे नीचे
जिस कूटस्थ पुरुष का वर्णन किया है वह तो समष्टि है और मनु देवता की उसके व्यष्टि रूप है। व्यष्टि रूप। कूटस्थः समष्टिः, मनवादी व्यष्टि। व्यष्टि। जीव भेदा मुने सर्वे विष्णु संकल्प विष्णु भूत्यंश कल्पिता विष्णोः भूतिः पुरा अस्माभिः भूतिः इति अधीतं। ते सर्वे जीवभूताः विष्णोः भूत्यंश कल्पिताः। ये मनवो देवता इत्यादीनां अथ व्यक्तेषु मनुषु प्रजातेषु पुनः पुनः विद्यैव अंशेन केनापि धेनुर्भवति शाश्वती। तो धेनुः विद्या एव, धेनुः विद्यापर्यायः। तो पूरा अव्यक्त महत्तत्वस्य विद्या गौर्यवनी ब्राह्मी वधूर वृद्धिर्मतिर्मधुः अख्यातिरीश्वरः प्राज्ञा इत्यादि इत्यादि किम् इत्यादि पर्यायेषु अत्र धेनु इति पर्यायः प्रोक्तम्। पुरा स्मर्यते भवता तत्र प्रतिसञ्चरस्य व्याख्याने धेनुः नाम अधेनुः धेनुः सर्गकाले स्थिति शस्यादीनां धेनुवत् पाचकत्वम् अधेनुवत् शोषकत्वम् प्रतिसंचर काले सर्गकाले पाचकत्वम् और स्थिति स्थिति इत्यादि भी शस्यस्य पोषणादि भी। तो तत्र धेनुरित्युच्यते विद्यैव अंशेन केनापि धेनुर्भवति शाश्वती। अत्र पुरा यद्यपि धेनोः विद्यायाः पर्यायत्वेनैव लिखितं तथापि विद्या एव केनचित् अंशेन धेनुर्भवति। धेनुरित्युच्यते विद्या मेघभावमुपागता। मेघ तत्र वर्षण सामान्यात् पयः क्षरति वर्षाख्यम मन्नादि परिणाम। तद वर्षण सामान्यात् मेघभावम् उपागताः। धेनुः मेघभावम् मापद्यते पयः क्षरति। पयः यथा धेनुः पयः क्षरति तद्वत् पयोदः मेघाः वर्षन्ति। तो तेन वर्षया वर्षणेन अन्नादीनाम् उत्पत्तिर्भवति। वर्षणादि सामान्यात् धेनुः इति विद्याया पर्यायः धेनुः, किन्तु अत्र अंशेन इति लिखितम्। पाठभेदे यदि विद्यैव आद्येन केनापि धेनुर्भवति शाश्वती। आद्येन केनापि आद्येन धेनुर्भवति तत्र अंशेन इति पौर्वापर्यविरोधः निरस्यते। पौर्वापर्यविरोधः न समायात्। पयक्षरति पयक्षरणादिवत् तु सामान्य। तत्तु वैद्यं पयः प्राश्य सर्वे मानवाः ज्ञानभ्रंशं प्रपद्यन्ते सर्वज्ञास्वत एव ते। ज्ञानभ्रंशम् अपि अत्र अस्य पदसंगतिः सम्यक् न लगति। तत्र ज्ञानं भृशम् इति लिख्यते। ज्ञानं भृशम्। तत्तु वैद्यं या वैद्यं नाम विद्या सा धेनुः। वैद्यं वैद्यं पयः प्राश्य तत् वैद्यं पयः विद्यायाः भवः वैद्यं तादृशं पयः जलं प्राश्य। तो वैद्यं साक्षात् तु सस्यादिसेचनेन तेषां परिपाक्वेन अन्नादिरूप पयः और पश्चात् ये कास तृणादि पोषणेन लौकिकाः धेनु गावः यं कासं खादन्ति ततः निर्गतं पयः साक्षात् पयः और अपर अर्थान्तरेपि पयः। प्राश्य सर्वे मानवाः ज्ञानं भृशं प्रपद्यन्ते। ज्ञानं भृशं प्रपद्यन्ते तैः ज्ञानिनः भवन्ति। कथं प्रपद्यन्ते सर्वज्ञा स्वत एव ते। ते स्वतः तादृशम् अन्नं भुक्त्वा या तादृशं विद्यया प्रभूत संभूतं वैद्यं पयः प्राश्य सर्वे सर्वज्ञा। तर्हि एव ये वर्तते पुराणादिषु कृतयुगे सर्वेपि ज्ञानिनः भवन्ति स्म। सर्वे विज्ञानिनः।
ततः प्रवर्त्यते शास्त्रं मनुभिः पूर्वजैस्तदा तदादिष्टेन मार्गेण ते यान्ति परमां गतिम्। तो सर्वज्ञा स्वतः एव शास्त्राध्ययनमन्तरेण यथा देवादीनां गुरुकुलवासो उपनयन गुरुकुलवास अध्ययनमन्तरेणैव जन्मना प्रतिभातवेदार्थाः भवन्ति विशुद्धसत्त्वप्राधान्यात् तद्वत् कृतादौ तेऽपि जीवाः ते एवमेव भवन्ति स्म। ततः प्रवर्त्यते शास्त्रं तदनन्तरं यद् तेषां ततः यदि निपातः भवति ज्ञानेन भ्रष्टाः यदानीं जायन्ते तो ते तदनन्तरं प्रवर्त्यते शास्त्रं मनुभिः पूर्वजैः सदा तदानीं पूर्वजैः मनुभिः ये मानवादिशास्त्राणि प्रवर्त्यन्ते ते तदादिष्टमार्गेण ते यान्ति परमां गतिम्। यदि ते ज्ञानभ्रष्टाः न सन्ति श्रीचरणा येन उक्तं तत् समीचीनमेव वर्तते। ज्ञानं वृषमेव तत्र सङ्गतिः वर्तते। ज्ञानं भृशं प्रपद्यन्ते सर्वज्ञा स्वतः एव ते एतावता समीचीनं। तथा ते प्रवर्त्यते ततः तैः प्रवर्तितं ततः प्रवर्तितं शास्त्रं मनुभिः पूर्वजैः प्रवर्तितं। यदि स्वतः ज्ञानिनः तर्हि शास्त्रानपेक्षः शास्त्राध्ययनं न अपेक्षते। यदि ततः ज्ञाने पूर्वजैः यत् प्रणीतं शास्त्रं तदादिष्टेन मार्गेण ते परमां गतिं प्राप्नुवन्ति। यदि स्वतः सर्वज्ञाः हि नाम सर्वात्मकाः ज्ञप्तिमात्राः तो तादृशाः सर्वज्ञाः यदि भवन्ति तर्हि शास्त्राध्ययनस्य कापि आवश्यकता नास्ति। किन्तु ये तत्र ये सर्वज्ञाः नावशिष्यन्ते तथा भ्रष्टाः ज्ञानभ्रंशहेतुः पयः प्राश्य सर्वे मानव वैद्यं पयः प्राश्य अथवा वैद्यं नाम यत् ये वैद्यं महत्तत्वात् विनिसृतं यत् पयः यद्वा ये अन्नादि ते भोक्तृत्वं ये भोक्तृत्वम् आपन्नाः ते भोक्तृत्वेन तेषां कञ्चित् सर्वज्ञत्वे संकोचः आयाति। तदनन्तरं ते साक्षात् मुक्ता न भवन्ति किन्तु शास्त्राणि अधीत्य शास्त्रोक्तेन मार्गेण परमं अनुष्ठानादिषु अनुष्ठानादिकं विधाय ते परमां गतिं प्राप्नुवन्ति। लेशतः सृष्टिरुक्तेयं भूतेः शुद्धे तरामुने। ये अशुद्धा सृष्टि शुद्धा सृष्टि पुरा प्रोक्तम तो द्विभिः अध्यायैः सप्तमे और षष्ठे शुद्धेतरा सृष्टि अत्रापि लेशतः सृष्टि कास्नेन तो तत्र नास्ति अत्र संक्षेपमात्रम् उक्तम् इति मुने नारद भगवान् नहिर्बुध्न्यः नारदाय ज्ञापयति। सुदर्शनेन या विष्णोः एवं भावेन भाव्यते। तो कीदृशी शुद्धेतरा सृष्टि यह विष्णोः संकल्प रूपेण सुदर्शनेन यादृशी सृष्टिर्भाव्यते तादृशी सृष्टिः संक्षेपेण प्रोक्ता। अध्यायद्वयार्थ संक्षेपः इदानीं षष्ठम पठ्यताम्। भूयश्च शृणु संक्षेपम्। भूयश्च शृणु संक्षेपम् इमं नारद तत्त्वतः एकाशक्तिर्हरेर्विष्णोः सर्वभावानुगामिनी देवी षट्पुण्यपूर्णा स ज्ञानानन्दक्रियामयी भाव्यभावकभेदेन साद्विधा भावमृच्छति भावगस्तत्र संकल्पः सुदर्शनमयो हरेः अव्याघातस्तु यस्तस्य सा सुदर्शनकामुनि ज्ञानमूलक्रियात्मासौ स्वच्छन्दचिन्मयः भाव्यो नाम परांशो यः सभूतिरिति गीयते संकर्षणादिभूम्यन्त शुद्धेतरविभागिनी संकर्षणादिव्यूहान्त शुद्धसर्गमयी स्थिता शक्त्यादिर्भूमिपर्यन्त शुद्धेतरमयी मुने अंशयो पुरुषो मध्ये यस्थितः स चतुर्युगः शुद्धेतरमयं विद्धि कूटस्थन्तं महामुने इयं विविधा भूतिः अंशयो पुरुषो मध्ये
अंशयो अंशयो पुरुषो मध्ये यस्थितः स चतुर्युगः शुद्धे धर्मयं विद्धि कूटस्थं तं महामुने इतीयं विविधा भूतिः नानातत्त्वमयी मुने सुदर्शनेन मरुता ज्वाले बहुधैर्यते आनुलोम्येन येन सर्गे तु प्रातिलोम्येन चाप्यये मध्ये च स्थाप्यते तेन कार्यते च तथा तथा। भूतेरंशस्य ये तु स्पष्टमेव एतावता यदस्माभिः अधीतं तत् संक्षिप्य संक्षेपे अष्टश्लोकेभ्यः सुदर्शनाधीनस्य सुदर्शनाधीनस्य वस्तुनः तुच्छता तुच्छता वस्तुनस्तुच्छता ये भूतेरंशः च नैवास्ति स्वल्पाल्पोऽपि महामुने यो न याति स्वजनमादौ सुदर्शन विधेयताम् सुदर्शनाधीनस्य वस्तुनः तुच्छता भूतेरंशः स नैवास्ति स्वल्पाल्पोऽपि महामुने यो न याति भगवतः यत् भूतिः इत्यस्य वर्णनं पुरा आगतः यः स्वल्पः अल्पोऽपि यः अंशः सुदर्शन विधेयतां यः न याति अनधीनस्य सुदर्शन अनधीनस्य तो संपूर्णे विश्वजाते यत्किमपि सुदर्शनस्य अधीनं नास्ति सः भूतेरंशः नैवास्ति इति प्रोक्तम् अनधीनस्य सुदर्शनस्य अधीनं यद् नास्ति तत् स्वल्प अल्पोऽपि सः सुदर्शन विधेयतां नायाति और भूतेरंशः स नैवास्ति अर्थात् तत्सर्वम् औपसर्गिकं भवति यत् भगवतः न सृष्टं तत् औपसर्गिकं भवति स्पष्टम् जगदाधारनिरूपणं नाम अष्टमोऽध्यायः विश्वाधारं गगनसदृशं किं भवति इति अस्मिन् अध्याये अध्येष्यामः सृष्टोवादिनां बहुधा विप्रतिपत्तिः नारदः ये श्वः अध्ययनं भविष्यति। ओम नारायणः परव्यक्तादण्डमव्यक्तसम्भवम् अण्डस्यान्तस्तु मे लोकाः सप्तद्वीपा च मेदिनी अद्य पूजा भविष्यति। नेत्रतंत्रम तम नेत्रनाथम भजे। पठ्यतां दिवाकर महाभागाः सन्ति। दिवाकर जी जी स्वामी जी नेत्रतंत्रं भवतां पार्श्वे आगतः अस्ति। हरिबुद्धसंहिता अपि वर्तते न वा? नहीं हरिबुद्धसंहिता इमे ये भवतां पार्श्वे ये केवी कृष्णन् महाभागानां किं हार्ड कॉपी पुस्तकं वर्तते यद्वा PDF वर्तते? पुस्तकं वर्तते स्वामीजी। अस्य PDF अन्विष्यताम् अन्विष्य एभ्यः प्रेष्यतां। पुस्तकं विना तु महत् कष्टम्। ये पौर्वापर्य संगतिः पुस्तकं यावत् हस्ते न स्थाप्यते तावत् दुष्करः। இன்னும் யோகா இந்த இதை போட இந்த பிளக்க பத்திரம் போடு.
सौम्यं रौद्रं तथा भीमं हम्म, विकृतं भावभेदतः किंचित शिवं अस्य मंगलाचरणं पठ्यते। भैरवं वीरनायकं द्वारेशा नवरंद्रघा हृदयगो वास्तुर्गणेशो मनः शब्दाद्या गुरवः समीरदशकं त्वाधारशक्त्यात्मकं चिद्देवोऽथ विमर्शशक्तिसहितः षाड्गुण्यमङ्गावली। लोकेशः करणानि यस्य महिमा तं नेत्रनाथं स्तुमः इदानीं पठ्यताम्। सौम्यं रौद्रं तथा भीमं विकृतं भावभेदतः सदा शिवं तुम्बूरुं च भैरवं वीरनायकम् एवं ध्यात्वा यजेद्देवं मानसैः कुसुमैः शुभैः सर्वैः अस्माभिः स्नानशौचादि व्यापारम् अधीतं। तदनन्तरं यागमण्डपप्रवेशः आसीत्। द्वारस्य देहल्यां द्वारे पार्श्वयोः द्वारदेवतानां पूजनादिकं विधाय तदनन्तरं मण्डपे प्रविश्य किं करणीयं, तत्र तुम्बुरु नारदादि गन्धर्वाणां भैरवं वीरनायकं भैरवं वीरं वीरनायकं वीरनायकं भैरवं भैरव एव वीरनायकः तं स्तुत्वा एवं ध्यात्वा यजेद्देवं मानसैः कुसुमैः शुभैः मानसकुसुमैः, हाँ जी, मानसैः कुसुमैः शुभैः एवं ध्यात्वा पदमे सर्वसिद्ध्यर्थं पश्चात् बाह्ये प्रपूजयेत् मानसैः कुसुमैर्यार्चा सात्विकी सा स्थिरा मता निर्माल्या परा शुद्धा मोक्षदा सिद्धिदा शुभा तस्मात् सर्वप्रयत्नेन मानसं यजनं ध्रुवं वेव प्रकर्तव्यं पश्चात् द्रव्यैस्तु विस्तरैः मानसैः कुसुमैः अर्चनं प्रोक्तं। तदनन्तरं कुसुमैः अर्चनं प्रशस्यते जी इत्यपि प्रोक्तम्। जी स्वगृहे देवतागारे संगमे गिरिमूर्धने तु प्रशस्ते तु भूभागे पद्मखण्डे सुशोभने आलिखेन मण्डलं चित्रं स्थितरेखोपशोभितं चतुर्द्वारं चतुष्कोणं सुसमं तु मनोरमम् शोभोपशोभा सम्पन्नं तन्मध्ये शशिमण्डलं पूर्णचन्द्रसदृशं रश्मिमालावलीयुतं तन्मध्ये अष्टदलं पद्मं सुसितं चन्द्रसन्निभं विचित्रकेसरोपेतं हेमकर्णिकमुत्तमम् तन्मध्ये देवदेवेशं स्वस्थानादवतारयेत् उत्तानौ तु करौ कृत्वा अङ्गुष्ठौ तु मध्यगौ आवाहयेत् ततो देवं त्रिदेह परिकल्पितम् अर्थात् आवाहनी मुद्रां दर्शयेत्। आवाहनी मुद्रा एवं भवति। किं करौ कृत्वा, उत्थानं तु करौ कृत्वा अङ्गुष्ठौ तु मध्यगौ पुनः पठ्यते। आवाहयेत् ततो देवं त्रिदेह परिकल्पितम् आवाहनी मुद्रां प्रदर्शयेत् इति भावः। स्वगृहे वा कुर्यात् स्थण्डिलं निर्माय, एवं विधं स्थण्डिलं निर्माय पुरा यत् प्रोक्तं तत् दीक्षावसरे एवं प्रोक्तम् आसीत्। एतेषां मृत्युजितमन्त्रस्य दीक्षावसरे ये सुरभिः गन्धादिभिः भूमिं विलिप्य तदनन्तरं शुचिवासांसि परिधाय आचार्यः एवं विधः सन् आचार्य सर्वाभरणभूषितः उष्णीषी रक्तालङ्कृतः सुगन्धि सुरभि द्रव्यैः सुरभिद्रव्यैः उपलिप्तगात्रः शिष्यं
दीक्षां कुर्यात्। तत्र यत् वेदीनिर्माणम् आसीत् तदासीत् दीक्षासमये। इदानीं प्रत्यहं पूजायाः कृते शौचस्नानादीनाम् अनन्तरम् अङ्गन्यासादिकं विधाय ध्यानं कृत्वा यागमन्दिरे तत्र सन्ध्यावन्दनादिपूर्वकं तदनन्तरं यागमण्डपे स्वगृहे वा देवता एवं कुर्यात्। वेदीस्थण्डिलं निर्माय तत्र मानसैः पुष्पैः सम्पूज्य पश्चात् आवाहनी मुद्रया, अस्य आवाहनी मुद्रा भवति, करौ उत्तानौ कृत्वा अंगुष्ठम् अन्तर्वर्ति आवाहनी मुद्रां प्रदर्श्य भगवन्तम् आवाहयेत्। तदनन्तरम् आलिखेन मण्डलं चित्रं सितरेकोपशोभितं चतुर्द्वारं चतुष्कोणं सुसमं तु मनोरमम्। ये एकः सितोपचारैः इति अस्य आगतः किं वर्णनं? सितोपचारः भगवतः मृत्युञ्जयस्य ध्याने सर्वं शुक्लं भवति। जी। अर्घ्य पाद्य जलं पुष्पाणि शुक्लाक्षतानि नैवेद्यं कर्पूरम् इत्यादिकं सर्वं शुभ्रं भवति, सर्वं धवलं भवति। अस्यैव सितोपचारः इति नाम आसीत्। सितोपचारैः सम्पूज्य। जी। अग्रे पठ्यताम्। आग्नेयादि विभागेन दलेष्वङ्गानि विन्यसेत्। पूज्यं श्वेतोपचारेण पुष्पाम्बरविलेपनैः नैवेद्यैर्विविधैश्चित्रैर्धूपैर्मृष्टैः सुधूपितम् हृद्यैः पानैश्च विविधैः भावभेदेन पूजयेत्। सर्वश्वेतोपचारेण इदानीम् आगतः सर्वश्वेतोपचारः। सर्वश्वेतोपचारेण शान्त्यर्थं पूजयेत् प्रिये। पुष्ट्यर्थं बहुभिर्मिश्रैः संभारैः संभृतैर्यजेत्। पश्चात् होमं प्रकुर्वीता यथा कामानुसारतः। त्रिमेखले वर्तुले च चतुरश्रे सुशोभने। हस्तमात्रे अन्ततः कुण्डे षडंशेनोर्ध्वमेखलः। मध्यमा द्विचतुष्केण द्वादशांशाधमा भवेत्। दैर्घ्याच्च पार्श्वतस्तद्वद षण्मध्याग्रे अङ्गुलत्रयाम्। तं साहस्रिके होमे द्विगुणं चायुते मतम्। त्रिपञ्चायुते होमे तु द्विगुणं तद्विधीयते। कुण्डं वै लक्षणोपेतं लक्षहोमे प्रशस्यते। नित्ये नैमित्तिके काम्ये शान्तौ पुष्टौ च वर्तुलम्। सर्वसिद्धौ प्रशस्येतः श्रीकाम्ये चतुरश्रकम्। शस्यते पूर्वमानेन शिष्टं वै कर्मभेदतः। संस्काराः तस्य कुण्डस्य कर्तव्या ह्यस्त्रमन्त्रतः। अधः खननमुद्धार इति क्षेपः प्रपूरणम्। सेचनं कुट्टनं चैव मार्जनं लेपनं तथा। प्रणवेन तु कर्तव्यं कुण्डस्य परिकल्पनम्। चतुष्पथं चाक्षवाटं वागीश्यागृहकल्पनम्। हसिना प्रणवेनैव अष्टसंस्काराः भवन्ति। वागीश्यावन्दनं। अष्टविधाः संस्काराः भवन्ति। यथा अस्माकं पञ्चभूतसंस्काराः क्रियन्ते, जी। तेषाम् अष्टौ संस्काराः सन्ति। जी। किं मार्जनम् उपलेपनं प्रस्तरणं मार्जनं, ये पञ्चभूतसंस्काराः कति सन्ति? पञ्चभूतसंस्काराः मार्जनम् उपलेपनं प्रस्तरणं जी। ये कुशादिभिः प्रस्तरणं क्रियते। पश्चात् ये
येषाम् अष्टौ खननम्, उद्धारः, ईतिक्षेपः, शर्कराङ्गारादित्यागः, प्रपूरणम् और मेजकम, सेचनम, कुट्टनम, मार्जनम, मार्जनम लेपनम। लेपनम। अष्टौ अष्टौ संस्कारान् निष्पादनकाले निष्पन्नस्यापि भावनया अस्त्रेण कृत्वा जी। प्रणवेन तु कर्तव्यं कुण्डस्य परिकल्पनम्। एवं तत्र कुण्डस्य परिकल्पनं प्रणवमन्त्रेण अस्त्रमन्त्रैः कुर्यात्। अस्त्राय फट् इति मन्त्रेण जी। यत् कुण्डस्य संस्कारास्तस्य कुण्डस्य कर्तव्यः यस्त्रमन्त्रतः केवलम् अस्त्राय फट् इत्यनेन क्रियते। यतो हि अस्मिन् वैदिकानां मन्त्राणां विनियोगः न भवति। परिसमोहनं किं भवति, भवतां दक्षिणभारते किं कथं क्रियते वेदी संस्कारः? मार्जनोपलेपन प्रस्तरण परिसमोहन पंचभूत संस्काराः भवन्ति। लिख्य उल्लेखनम, उल्लेखनम सुमूलेन उल्लिख्य नैऋत्यकं में किञ्चित् निक्षिप्यते, विसृज्यते। सुमूलेन विलिख्य रेखात्रयं विलिख्य ऊर्ध्व दक्षिणादारभ्य उत्तरपर्यन्तं, पश्चिमादारभ्य पूर्वपर्यन्तं, तत्र मध्ये तत् कुशो वा दर्भो वा सन्निवेशे तत्तत् मन्त्रेभ्यः क्रियते। क्रियते। मन्त्रेभ्यः क्रियते। अत्र मन्त्राणां विनियोगः नास्ति। आगमिकत्वात् प्रकरणस्य केवलम् अस्त्रमन्त्रेण, अस्त्राय फट् इति मन्त्रेण एव सम्पूर्णं क्रियते। अथ खननमुद्धारः, खननम् आरभ्य उद्धारपर्यन्तं तत्सर्वम् एतावता पञ्चभूतसंस्काराः अस्त्रमन्त्रेण क्रियन्ते। उत्पुंसनं प्रणवेन तु कर्तव्यं कुण्डस्य परिकल्पनं। कुण्डस्य यत् परिकल्पनं क्रियते, कुण्डस्य तत् प्रणवेन क्रियते। चतुष्पदं चाक्षपाटं वागीश्यागृहकल्पनम् असिना अत्र असि नाम ये स्फ्यः भवति। स्फ्यः प्रणवेन कल्प्यते। अक्षपाट वागीशी गृहं तत्सर्वं परिकल्प्य वागीश्याः गर्भे वागीश्वरस्य गर्भाधानं परिकल्प्य अग्नेः तत् संस्काराः क्रियन्ते। प्रणवेनैव वागीश्या आवाहनं पुनः अर्चनं देवी कर्तव्यं त्रितत्वेन। तो तदनन्तरं तत्त्वत्वेन, आत्मतत्त्वेन, विद्यातत्त्वेन, शिवतत्त्वेन, त्रितत्त्वेन अर्चनं कुर्यात्। यद् त्रुटितं वर्तते भवतां प्रत्यां किं समीचीनं वर्तते यद्वा अत्रापि खण्डितं? देवी कर्तव्यं त्रितत्त्वेन खण्डितम्, अग्रे खण्डितम्। अत्र उक्षणं तथा इति। उक्षणं तथा उपरि योजनीयं। त्रितत्त्वेन उक्षणं तथा प्रोङ्क्षणम्, आत्मतत्त्वेन, विद्यातत्त्वेन, शिवतत्त्वेन प्रोङ्क्षणं क्रियते। अस्त्रेण ताडनं कृत्वा संस्कृत्य विधिपूर्वकं क्रियाशक्तिस्वरूपेण कौण्डल्या कुण्डकल्पनं। यथा कुण्डलिनी शक्तिः वर्तते, चिदग्नि अधिष्ठिता कुण्डलिनी, तद्वत् कुण्डल्याः कौण्डल्या कुण्डकल्पनम्। एवं कुण्डकल्पनं क्रियते। ज्ञानशक्तिस्वरूपं तु वह्निं तत्रोपकल्पयेत्। कुण्डलिन्यां चिदग्निः ज्ञानशक्तिरूपिणी अग्निं कल्पयेत्। वह्निमादाय पात्रस्थं पंचसंस्कार संस्कृतं। वह्नेरपि संस्काराः भवन्ति। पंचसंस्काराः वह्ने अग्नेः निरीक्षणादिचास्त्रेण कवचेन अवगुण्ठनम्। अस्त्रेण निरीक्षणं, कवचेन अवगुण्ठनम्। अवगुण्ठनं भवति। एवम् अवगुण्ठनं प्रणवेन आहुति पंच हुत्वा क्रव्याद शुद्धये। ये क्रव्यादि अंशः यथा अस्माभिः निस्सार्यते तो तस्य कृते येषां पद्धत्यां प्रणवेन पंचाहुतिः आहुतयः दीयन्ते।
क्रव्यादशुद्धये विश्वाग्न्यापादनं पश्चात् वैश्वानराग्निः वैश्वानराग्निः पश्चात् कुर्वीत भ्रामयेत्तदा। क्रव्यादत्वं समाशानिकत्वं तच्छुद्धिस्तृतीयः। वह्निम् आदाय पात्रस्थां कांस्यपात्रे तथा अन्यत्र श्रोत्रियागारात् अंगाराः आनीयन्ते कांस्यपात्रे ताम्रपात्रे वा। ताम्रपात्रस्थं अग्निं प्रणयेत्। नहीं, ताम्रपात्रे भवति। स्वाभिमुखम् अग्निं कृत्वा जानुभ्यां धरणीं स्पृशन् जान्वाचा अग्निः एवं हे अग्ने मम अभिमुखो भवेत्। अभिमुखो भव। तत् अग्नेः निरीक्षणं प्रोक्षणं क्रव्यादि अंश केचन अंगाराः पृथक् क्रियन्ते क्रव्यादीनां कृते क्रव्यादंशम् और विश्वाग्निरिति तत्त्वात्मा शिवाग्निस्तदपादानं नामकरणं त्रिधा भ्रामणं त्रिधा वेद्योपरि त्रिधा भ्राम्य तत्र अग्न्याधानं प्रायशः एक एव एकसदृशम् एव सर्वत्र क्रियते। बीजरूपं ततो वह्निम् आत्मानं परमेश्वरं मायां तु वागीशीं योनौ संक्षेप्य संक्षिपेत वर्तुलीकृत्य ये अग्न्याधान विधानं। ततो वह्निम् आत्मानं परमेश्वरम् आत्मानं वह्निं बीजरूपं ध्यात्वा माया शक्तिं और वागीशीं शक्तिं योनिं ध्यात्वा तस्मिन् यथा वागीशी गर्भे वागीश्यां गर्भाधानं भवति तद्वद् विश्वाग्नौ पूजनं। वैश्वानराग्निः अत्र विश्वाग्नि इति पदेन निर्दिष्टः। पूजनं प्रणवेन तु ओंकारेणैव विश्वाग्नि वैश्वानरस्य पूजनं क्रियते। कर्तव्यं तन्मुखे पश्चात् संस्कारस्तु। श्रीचरण प्रसिद्ध मंत्र वर्तते चत्वारि शृङ्गा त्रयोस्य पादः। पात्रस्थाम् अग्नेः पंचसंस्काराः भवन्ति। वेद्याः अष्टौ संस्काराः पात्रस्थायाः पंचसंस्काराः। आहिता यदानीम् अग्निः आधीयते स्थाप्यते अग्नेः स्थापनं यदानीं जातं तदनन्तरम् अग्नेः गर्भाधानं संस्काराः क्रियन्ते। शिवाग्नये नमः इति पूजात्म संस्कार मुखा आविर्भावी संस्कारान् कुर्यात्। तदनन्तरं गर्भाधानं पुंसवनम् अमुको शिवाग्नेः गर्भाधान संस्कारं करोमि पुंसवनं करोमि सीमन्तोन्नयनं करोमि इतिवत् गर्भाधानं पुंसवनं सीमन्तोन्नयनं तथा वक्त्रकल्पनं निष्क्राम सीम ग्रीवादिकल्पनं जातकर्म तथैवात्र निष्क्रामो नाम कल्पना। यथा गर्भात् डिम्बः निस्सरति तद्वत् तस्य वक्त्रकल्पनं निष्क्राम सीम ग्रीवादिकल्पनं जातकर्मे अंतर्भूता तथैवात्र निष्क्रामो नाम कल्पना। तदनन्तरं तस्य नाम भवति नामकरणं नाम शिवाग्नि इति नाम क्रियते। निष्क्रमणं गृहात् बहिः निस्सार्यते जलस्पर्शादिकं क्रियते। सर्वे चूडाद्या ये तु बालान्ता पूर्णाहुत्यैकया पूर्णाहुत्या चूडाकर्मम् आरभ्य सर्वेषां संस्काराणां तेन एव एकया एव आहुत्या पूर्तिः भवति। संस्काराणि बालस्य ब्रह्मचारिणो अन्ते ते भूता उद्वाहादयः। बालान्तः ब्रह्मचारिणो अन्ते ये भूता उद्वाहादयः। ये वालात् केशांत वालांत इति स्थाने वालान्तम् इति स्यात्। केशान्त स्नानमुद्वाहो उद्वाहादाय। तदनन्तरं विवाह संस्कारः शिवाग्नेः चूडाकर्म संस्कारं करोमि उपनयनं करोमि समावर्तनं करोमि। तदनन्तरं विवाहः क्रियते एकाहुत्या बालान्त संस्काराः। संस्कारान् अपि सर्वास्तान् वर्णौ मूलेन पूरयेत्। तदनन्तरं मूलेन यत्पुरा किमासीत् ओम जुंस स्वाहान्तम् अपि केचन इच्छन्ति। स्वाहान्तम् होमन्ते स्वाहान्तं स्वाहाकरं वर्तते।
स्वाहा शिवशक्तिमयो तत्र कल्प अस्मा स्वाहान्तम् अपि भवति तत्र होम अस्माकं क्रमे मां पालय पालय इत्यादिकं वर्तते मां पालय पालय ओं जुन्सा मां पालय पालय स्वाहा ये अस्माकं श्रीविद्याक्रमे अस्य रश्मिसृक् रश्मिमालावर्तने अस्य विनियोगः भवति तत्र मां पालय पालय स्वाहा इत्यादिकं वर्तते ओं जुंसा मां पालय पालय स्वाहा चूडाद्यान् सर्वसंस्कारान् वह्नौ करोमि स्वाहा वह्नौ वह्नेर्वा करोमि षष्ट्यन्तं शिवशक्तिमयो तत्र कल्पयेत विधानवित् तत्र कामेश्वरी कामेश्वरी इति ध्यान ये कुर्यात् सुखस्रुवौ तौ दृढौ कार्यो क्षीरवृक्षसमुद्भवौ क्षीरकण्टक श्वेतार्क इत्यादीनां दृढौ सुखस्रुवौ निर्मेय निर्मे क्षीरवृक्ष अर्क इत्यादि सर्वं तत् न उच्यते चूडाद्यान् सर्वसंस्कारान् वह्नौ करोमि स्वाहा इति एकया एव आहुत्या चूडाकर्मम् आरभ्य और समावर्तनान्तम् अर्थात केशान्त संस्काराः एकया एव आहुत्या क्रियताम् अत्रापि किं श्राद्धे कुर्यात् न विस्तरः इत्यादि अत्रापि तत्सर्वं संक्षिप्य एव अनुष्ठेयम् इति भङ्ग्या अभिप्रीयते अभिप्रेयते ओम भूर्भुवः स्वः प्रजापतिः नमः तदत्र न अपेक्षते चूडाकरणात् यच्च अवलोक्यताम् सृक्स्रुवा ये वर्तते सृक्स्रुवा शिवशक्त्यात्मकौ श्रीपर्णी बिल्व इत्यादि उत्तरौ क्षीरवृक्षः श्वेतं मंदार अर्क इत्यादीनां मदार अर्क श्रीपर्णी और बिल्व इत्यादिभ्यः इत्यादि काष्ठेभ्यः निर्मितं सृक्स्रुवा च निर्मीयताम् अन्यत्र भावभेदेन कार्यो कर्मानुसारतः यत्र यदि काम्य क्रियते तत्र काम्यकर्मेषु यत्किमपि भवति तदेव करणीयम् षट्त्रिंशत् अङ्गुलमानेन सृग्वा बाहुप्रमाणतः अङ्गुलमानेन षट्त्रिंशत् बाहुप्रमाणेन बाहुपर्यन्तं बाहो वस्वङ्क कलौ सन्धि कलादलं तद्वद पुण्य पाणि उपबाहुश्च तत्र इदं कुरुपरम् आरभ्य यद् बाहुपर्यन्तम् सडंसपरिणाहेन दण्डः कुम्भसमुत्थितः कुम्भो मूले घटाकृति सन्निवेशः तत्र मूले घटसदृशं निर्मीयताम् अस्य कीदृशः दण्डः स्यात् चतुरङ्गपीठाग्रः सर्वतश्चतुरङ्गः पीठं चतुष्किकाकारं तत्पीठं कमलोदरं कर्तव्यं दण्डमध्ये तु द्व्याङ्गुलायत वर्तुलम् अर्धांगुल समुत्थेयं विचित्र रचनांगुलम वेदिका अष्टांगुलाकार्या चतुरस्रा सुशोभना अधपदमनिविष्टा तु ऊर्ध्वं पंचांगुलायतम पद्म पद्म सदृशा उपरि तस्य उपरि पंच अंगुल आयतनं पंचांगुल परिमितां वेदिं खातं तु त्र्यंगुलं कार्यं त्र्यंगुलं तस्य गहनं स्यात् तदूर्ध्वे वर्तुनं क्रमात् अर्धांगुल प्रमाणेश तिलकैरुपशोभित अर्धांगुलेन तिलक इत्यादिकं तत्र तिलकं नाम रचना विशेषः तच्च पार्श्वचतुष्कं च चतुष्कोण समन्वितं शिल्पि विज्ञान रचना नानासु रचनं च यत् एवं वेदी निर्मीयते कंठ एकांगुलः कार्यः तस्य वेदी तस्य कंठभागः एकांगुलः तत्र विभक्तिताः पार्श्वयोस्तु तथा कार्यं मुखं सप्तांगुलं स्मृतम् इति दैर्घ्यात् तत् पार्श्वतोष्टौ तु द्वौ भागौ ह्रासयेत् क्रमात् मुखाग्रं तत्त्रिभागं तु द्वौ भागौ तस्य पार्श्वतः वर्तयेत वेधयेत् तत्तु कनिष्ठाङ्गुली मानतः
निम्नं निम्नतरं कुर्यात् यावद् अग्रमुखान्तरं वेदिका निर्माण विधि पार्श्वयोश्च तथा कार्या विचित्र रचना शुभा हस्तमात्रं स्रुवं कुर्यात् स्रुवम् एक हस्तमात्रं बाहुमात्रं कुर्यात् मूलपीठं त्रिशाखिनं मूले शाखात्रयं मध्याग्रपीठपदमाङ्कं कण्ठेऽङ्गुलसुवर्तुलं कंठे अंगुलमानं तस्य वर्तुलाकारं च चतुरंगुलदीर्घं तु द्विपुटाग्रं सुवर्तितम् अंगुष्ठ पर्ववत् खातं गोष्पदाकृति कारयेत् स्रुवमानं कनिष्ठांगुमालेन प्रतिशाखं तु वर्तुलं वर्तयेद् रचनायुक्तं कर्षापूरित वक्त्रकम् कर्षापूरितं कर्षेण खातं वक्त्रखातस्थानं यस्य तादृशं स्रुवं कुर्यात्। सुवर्णमुद्रया कर्षः सुवर्णमुद्रया चतुष्पला भवेत् पूर्णा चतुष्पल सुवर्णेन तत्र खचितं स्यात् सृक्खातं घृतं परिमाणं न परिचिन्न चतुष्पला भवेत् पूर्णा सृक्शक्तिश्च स्रुवः शिवः क्रियाशक्तिश्च वैकुण्ठं ज्ञानशक्तिस्तथा नलः। एतत् ज्ञानेच्छा क्रिया इति तिसॄणाम् अत्र भावना क्रियते। सृक् शक्तिः सृक् स्रुवा शिवः क्रियाशक्तिः कुण्डं ज्ञानशक्तिः वह्निः। एवं संपाद्य विधिवत पश्चात् होमं समारभे। एवं विधिवत संपाद्य तत्तत् अवयवेषु उपस्करेषु तत्तद् बुद्धिं कुर्वन् पश्चात् होमं समारभे। तो इदानीं कामना भेदेन द्रव्य ये तत्र शाकल्य आज्य इत्यादि भेदः वर्तते। तिलै क्षीरयुतैर्होमात् शर्करा घृत संयुते महाशांति प्रजायेत तत्क्षणात् नात्र संशयः। शांत्यर्थम तिल शर्करा घृत तिल शर्करा क्षीर युतैर्होमे शर्करा घृत संयुते तिल क्षीर शर्करा घृत संयुते तिल क्षीरैः होमेन शांतिर्भवति। आदौ चैवाज्य संस्कारान् कुर्याद् होम ततः परम्। अत्र प्रसंगाद् उक्तम्। तो चरुद्रव्यम आज्य संस्कारान् कुर्यात् अधिश्रयणं मधुवासं भ्रमणं स्थापनं तथा निरीक्षणं तथा श्रेण नीराजनमतः परं पर्यग्निकरणं चैव तथैवोत प्लव संप्लवो अस्त्रेणैव तु कर्यात्। तत्र उत्पूय त्रिरुत्पूय और किम आज्यावेक्षणं यथा वैदिकेषु होमेषु भवति तदत्र करणीयं केवलम् अस्त्रेणैव एतेषां भाण्डात् पात्रे प्रत्यावनम् अग्नेरूर्ध्वं स्थापनं प्रगालनं कुण्डस्य परितस्त्रीः नयनं योनौ स्थापनं आज्यस्थाल्याः तत्र तेजसा परतेजोमयत्वापादनं दर्भोल्मुखेन प्रकाशनं ज्वलद्दर्भस्य अन्तः प्रक्षेपः। वैदिके यत्किमपि क्रियते किन्तु तत्तत् वैदिकैः मन्त्रैः न करणीयं। केवलम् अस्त्रेण अस्त्राय फट् कराभ्याम् अंगुष्ठानामिका गृहीत पवित्रेण त्रिरूर्ध्वं प्रेरणं यत् त्रिरुत्प्लवनम् इति उत्प्लवः उत्प्लवनं कराभ्याम् अंगुष्ठानामिका गृहीत पवित्रेण प्रेरणं त्रिवारम् उत्पूयनम् उत्प्लवनं क्रियते त्रिरधः प्रेरणम् अधिश्रयणादीनां आज्यस्य नवसंस्कारान् कृत्वा अस्त्रेण अर्चनं मूलेन अमृतीकरणम्। तो अत्र प्रसंगात् प्रोक्तं पुरा होमादि द्रव्याणां पश्चात् आज्य संस्कारः अपि अपेक्षते इति कस्यचित् आशंका स्यात् चेत् तो आज्य संस्काराणि नवविधानि यानि कानिचित् सन्ति तानि अस्त्रमन्त्रेणैव विधेयानि। दर्भास्तरविष्टराणि परिधीनस्त्रमन्त्रतः। परिधिः द्रव्यस्य प्रस्तरणम् और विष्टरम ये प्रागुदग्र
किं कुशाग्रेषु आसनादः स्थाप्यन्ते न वा? स्थाप्यन्ते। तद् विस्तरः परिधीन् अस्त्रमन्त्रतः, ये परिधीनाम् अस्त्रमन्त्रेणैव तत्र कल्पना क्रियते। सूर्या चन्द्रमसौ बाह्ये कल्पयेत प्रणवेन तु ततस्य बाह्यं सूर्यचंद्र इत्यादि सोमाय अग्ने नमः अग्निशोमाभ्यां नमः इत्यादि, और कृष्ण पक्षे सूर्याय दक्षिणात् अग्ने स्वाग्नि सूर्याभ्यां नमः इति स्वच्छंद तंत्रे यत् प्रोक्तं तया रीत्यात्र करणीयम्। भावयेत नवजिह्वं तु, देखो अत्र नवजिह्वा सन्ति अस्माकं सप्तजिह्वा। अत्र नवजिह्वा अग्ने मनवः जिह्वा सप्तधात्वा यजन्ति योनिरा प्रीणस्व घृतेन स्वाहा। सप्तते अग्ने समिधः सप्तजिह्वा सप्तर्षयः सप्तधाम प्रियाणि सप्तहोताः सप्तधात्वा यजन्ति सप्तयोनिराप्रणस्व घृतेन स्वाहा इति सर्वत्र सप्तयोः। सप्तते अग्ने समित सप्तजिह्वा, अत्र भावयेत नवजिह्वं तु। श्रीचरणः सर्वत्र वेदे यत्र यत्र सप्तशब्दः वर्तते तत्र पूर्णत्वम् इति यदि पूर्णता सिद्ध्यति वा इति सप्तयतु सप्त शब्देन इत्यनेन सप्तेन प्रातिशाख्येषु येषां निर्णयः भवति। क्वचित् पञ्च इत्यस्य पूर्णत्वं, पङ्क्तिं वा इदं सर्वं पाङ्क्तेन वा इदं सर्वं व्याप्तं पंक्तिः पंचसंख्या विवेक्षेण। अत्र सप्तधात्वा यजन्ति योनिराप्रणस्व घृते सप्तते अग्ने समिधः सप्तजिह्वा, सर्वदा सप्तजिह्वा सप्तहस्तासो अस्य, ये अग्नेः सप्तसंख्या। अत्र नवसंख्या का कश्चित् ये आगमेषु नवजिह्वा सन्ति। राज्यार्था दाहजननी मृत्युदा शत्रुहारिका, राज्यार्था दाहजननी मृत्युदा शत्रुहारिका वशीकर्त्री उच्चाटनी स्यात् अर्थदा मुक्तिदायिका सर्वसिद्धिप्रदात्येते अग्निर्जिह्वा प्रकीर्तिता। अग्निर्जिह्वा कल्पयामि, पूर्णां मूलेन पातयेत्, पूर्णाहुतिं। दाहजनी की नवविधा वर्तते। तेषां राज्यार्था दाहजनी मृत्युदा शत्रुहारिका वशीकर्त्री उच्चाटनी अर्थदा मुक्तिदायिनी सर्वसिद्धिप्रदा। एवं नामकाः प्रागादिमध्यान्ता अग्नेः कल्प्या, अग्निर्जिह्वाः कल्पयामि इति ऊहेन। ततःपश्चात्तं मन्त्रं साङ्गं मध्यगतं यजेत, एवं कृते तु जुह्यात् मन्त्रं कर्मानुसारतः, पयसा घृतयुक्तेन पुष्टिर्भवति शाश्वती। पुरा यत् प्रोक्तं तत्र सर्वप्रशमनार्थं ये तिल गोक्षीर शर्करा क्षीर शर्कराभ्यां यत् होमः क्रियते तत् सर्वशान्त्यर्थं भवति। पुष्ट्यर्थं पयसा घृतयुक्तेन, पयसा दुग्धेन घृतयुक्तेन तस्मिन् घृतं दत्वा पुष्टिकरम्। घृतगुग्गुल होमेन पूर्णायुर्भवति ध्रुवम्। घृतगुग्गुल होमेन आयुष्कामः श्रीकामः श्रीधनादिकामः पदमान्, घृतक्षीर परिप्लुतान् पदमान् जुह्यात्। तत्र पदमान् नाम शुष्क कमलपुष्पान्। श्वेतकमलपुष्पं वर्तते अथवा शुष्कं? श्वेत कमल पदमान् इत्येव लिखितं, तत्र श्वेत इत्यस्य कश्चित् आग्रहः नास्ति। राज्यकामस्तु बिल्वानि त्रिमध्वक्तानि होमयेत्, मधुना अभ्यक्तं बिल्वफलं होमयेत्। क्षीरवृक्षसमितिभिस्तु होमाद् आरोग्यमाप्नुयात्। क्षीरवृक्षेण या क्षीरवृक्ष अर्क इत्यादिभिः होमेन आरोग्यं भवति। प्रशस्त समिधा होमात्, प्रशस्त
तरुजेनले प्रशस्तः भविष्यति ये ब्रह्मपालाश इत्यादीनां पालाश शीतलनाथ अपामार्ग समीपे वर्तते वा? अपामार्गः अपि प्रशस्तमेव। अपामार्ग सर्वान् कामान् अवाप्नोति सत्यमेव न संशय चान्यथा व्रीहि सप्तक होमेन धनार्थी धनवान् भवेत्। सप्तधान्येन यदि होमः क्रियते तर्हि धनलाभः भवति। एवं शुभफलान् होमान् उक्ता उच्चाटनादि फलम्। एतावता अशीतिपर्यन्तं ये शुभफलं विहितं यत् प्रोक्तं कामनावेद मुख्यतस्तु केवलं भगवतः मृत्युंजित भट्टारकस्य प्रीत्यर्थं क्रियते, अन्यथा क्रियते तत्तत् कामना भेदेन। इदानीं प्रायश्चित्तम् अविहितं प्रायश्चित्तं ये निषिद्धम् उच्यते। ईहितं काममुद्दिश्य ईहितं होममाचरेत् पयसा केवलेनैव होमात् मृत्युं जयित्रोम। केवलं दुग्धेन हुत्वा मृत्युंजयी भवति, अर्थात मृत्युं जयति। चतुर्थे अथ दीक्षां प्रवक्ष्यामि भुक्ति मुक्ति फलप्रदां। दीक्षां विना यथा वैदिकानाम् उपनयनं विना कस्मिंश्चित् अपि वैदिके कर्मणि अधिकारः न भवति, तद्वत् आगमे तंत्रागमेषु दीक्षां विना और पुरश्चर्यां विना कस्मिंश्चित् काम्ये अधिकारः न भवति। तो एतावता यत् कृतं तत् केवलम् उल्लेखमात्रं कृतं, केवलं ज्ञानाय प्रोक्तम्, अनुष्ठानाय नहीं। कामभेदेन अनुशान्तिः आरोग्यः श्री और किमासीत् राज्यादि कामनया यत् यत् कामना भेदेन यथा तत् आज्यादि और समिति इत्यादि भेदः वर्तते, तत्सर्वं ज्ञानाय प्रोक्तम्, अनुष्ठानाय नहीं। अनुष्ठानार्थं तस्य पूर्वं दीक्षा अनिवार्यम्। अथ दीक्षां प्रवक्ष्यामि भुक्तिमुक्ति फलप्रदां तत्त्वयि शतनिशतार्धेन तदर्धेन अथ पंचभिः त्रिभिरेकेन वा कार्या परापर विभूतये। तो ये दीक्षा कथं भवति? दीक्षा भवति षट्त्रिंशत् तत्त्वेन नाम तत्त्वशोधनेन। षट्त्रिंशत् तत्त्वानाम् अस्माभिः पठितं। षट्त्रिंशत् तत्त्वसन्दोहः इत्यस्मिन् ग्रन्थे षट्त्रिंशत् तत्त्वानां वर्णनं। तत्त्वेभ्यः दीक्षा कुर्यात् यद्वा षट्त्रिंशत् अर्धेन, षट्त्रिंशत् अर्ध अष्टादशेन, अष्टादशेभ्यः कुर्यात् यद्वा तदर्धेन नवभिः कुर्यात् यद्वा पञ्चभिः कुर्यात् त्रिभिर्वा कुर्यात् यद्वा एकेनैव परापरिभूति। एकेन नाम यतस्य भवेत् दीक्षा निर्वाणगामिनी एकाक्षरे प्रासादमन्त्रेण वा दीक्षां कुर्यात्। ज्ञानवती दीक्षा षडध्वदीक्षा शिवसाम्यदात्री यस्मिन् निरुद्धा श्रुतिगेधिकारे प्रणम्य नेत्रं तत्शक्तिबुद्धः प्रवर्तये लोकहितेच्छया तम्। ज्ञानवती हिंदी व्याख्या। ज्ञानवती हिंदी व्याख्या। तो पृथिव्यादि शिवान्तानि षट्त्रिंशत् तत्त्वानां दीक्षा, तदनन्तरं तदर्थम् अष्टादश भूतानि पंच प्रकृतिः। अष्टादश महाभूतानि पंच प्रकृतिः। पुरुषो रागो नियतिः ये शक्तिः। अत्र अष्टादश भूतानि पंच प्रकृतिः। पुरुषः रागः नियतिः शुद्धविद्या कालः 10 कला माया विद्या इति 10 ईश सदाशिव शक्ति शिवः 18। तदर्थमपि प्रकृति पुरुषः नियतिः कालो माया विद्या ईशा सदाशिवः इति 9। सर्वेषामेव
पृथिव्यादि प्रकृत्यन्तानां पृथिव्यादि बुद्धि पर्यन्तानां प्रकृत्यौ प्रकृत्याम् अंतर्भावः ततः ऊर्ध्वं पुरुषनियति काल माया और राग इत्यादि नाम अत्र समावेशः नास्ति। नियति इत्यस्मिन् मायायां समावेशः, अवशिष्टं यथावत् वर्तते। षट्त्रिंशत् तत्त्वानि तदर्थम् अष्टौ, तदर्थं नव, तदर्थं वा पंच। पंच अथवा त्रीणि। पंच पृथिव्यादीनि। कला दीक्षा अस्य नाम। कला प्रतिष्ठा विद्या शांत्यातीता एवं पृथिव्यादीनि पंच पृथिव्यादि कलानां दीक्षा। त्रीणि भुवन शक्ति शिवाख्यानि। भुवन ये षट् सर्वेषाम् एव भुवनानाम् एकस्मिन् भुवनम् इति पदेन ग्रहणं। शक्तिः शिवश्च। माया सदाशिव शिव व्याप्तीनि त्रीणि। एकं तु अशेषं विश्वादि शिवतत्त्वम्। यद्वा कालाग्नि शिवतत्त्वं यत् सकार औकार विसर्ग इत्यस्य मंत्रोद्धारे अस्माभिः अधीतं परात्रिशिकायां। सारणेन तृतीयं व्याप्तम्, औकारेण त्रिशूलेन चतुर्थकं, विसर्गेण पराव्याप्तिः, विसर्गेण किं महादेवी पराव्याप्तिः उदारिता। एवं कश्चित् श्लोकः संग्रह श्लोकः वर्तते तत्र एकेन। एवं त्रिविधा षट्प्रकारां दीक्षा। षट्प्रकारा दीक्षा 37, 18, 9, 5, 3, 1। षट्प्रकारां तत्त्वदीक्षाम् उद्दिश्य कलादिदीक्षाम् अप्युद्दिशति। कलाभिः पंचविर्बाध पदैर्दीक्षा अथवा पुनः वर्णैः पंचाशता व्यापी मंत्रैर्वा भुवनैस्तथा। ये यथा अस्माभिः तन्त्रसारे पठितं कर्म विभागः अस्मिन् स्वच्छन्दतन्त्ररीत्या लिखितम् अस्ति। स्वच्छन्दतन्त्रे पठ्यतां रामसभा ये किं दिवाकर महाभाग जी। कलाभिर्वाथः पदैर्दीक्षा अथवा पुनः वर्णैः पंचाशता वापि मंत्रैर्वा भुवनैस्तथा। निवृत्तिः प्रतिष्ठा विद्या शांता शांत्यतीता कला। पूर्वादिनित्या मात्रिकानुसारेण श स श व ल र य म भ प प मालिनी तंत्रे श्री पूर्वे ये विपरीत क्रमेण श व ल र य म भ व ये मालिनी विपरीतं नहीं, मालिनी नहीं, विपरीत पदे विपरीतं क्षकारम् आरभ्य ककार पर्यन्तम् इति 9 पदानि। विश्व विश्रांति स्थानत्वात् विसर्गाद्यकारान्तं तु 10मं पदम्। श्री स्वच्छंद दिशा तत्पृथक् न उल्लिखितम्। अकारः पृथक् न उल्लिखितम्। तस्मिन् केवलं 9 कलाः निवृत्तिः प्रतिष्ठा इति आहत्य 9 पदानि सन्ति। क्षकारम् आरभ्य ककारपर्यन्तं 10मं भवति अकारः विसर्गान्तः। तत् पृथक् न उल्लिखितम्। स्वच्छंद ये श्री पूर्व शास्त्रे एवं लिखितम्। इदानीं स्वच्छंद शास्त्रे 9 प्रस्तार उक्तानि 81 उकारादीनि पदानि। तत्र 9 प्रस्तारः भवति। अग्रे लिखितं 9 प्रस्तारः
तत्र 81 पदानि सन्ति, केवलं 9 पदानि एव। नव नव 81 पदानि सन्ति, नव पञ्चपदानि कवर्ग इत्यादीनि 5, यरलव और शशस ह अष्टमः क्ष नवमः, एवं ये खट्त्रिंशत्, अष्टादश और नव इति संख्या एवं पूरितम्। एतैः सर्वा प्रकर्तव्या, एतैः सर्वैः प्रकर्तव्या कार्या एकतमाथवा सर्वैस्तु समुदायेन शक्ति व्यक्ति स्वरूपतः व्यक्ति स्वरूपतः वा एकेन वा कुर्यात्, सर्वेभ्यः वा क्रियात्, समष्टि षड्भिः वा एव कुर्यात्, एवं विवक्षा वर्तते। यथा विभव सारेण ये दीक्षा आचार्येण दीक्षा कथं करणीयम् इत्यत्र व्याख्यातम्। वागीशी पूजनं कार्यं तद्गर्भे योजयेत् पशुं, गर्भाधानं तु जननम् अधिकारो लयस्तथा भोगकर्मार्जनं चैव निष्कृतिस्तदनन्तरं मूलमन्त्रेण कर्तव्यम्। तदनन्तरं वागीशी पूजनं वागीश्वर्याः, तदनन्तरं वागीश्वरी गर्भे पशुम् अर्थात यस्य दीक्षा भवति तस्य शिशुः पशुः वा इति पर्यायाः सन्ति, तं वागीश्वरी गर्भे योजयेत्। तदनन्तरं तस्य गर्भाधानं जननम् अधिकारः लयः भोगः कर्मार्जनं निष्कृतिः तत्सर्वं मूलमन्त्रेणैव कार्यं। मूलमन्त्रं तु मृत्युजित् मन्त्रमेव। निष्कृति शतहोमा द्विजत्वापत्ति रुद्रांशापत्ति चिन्तयेत्। पाशच्छेदस्तथा स्मृतः अस्त्रमन्त्रेण विश्लेषानन्तर भावितया स्मृतं पाशसूत्रस्य छेदनमन्त्रेण छेदम् अस्त्रमन्त्रेण कृत्वा तेनैव पाशस्य अस्त्रमन्त्रेण दाहस्तु भस्मीकरणतत्स्थिते शिखाच्छेदं ततो होम मूलेनैव तु योजयेत्। ये शिखाच्छेदाः भवति केवलं संन्यास अंतिमा दीक्षायाः समये। शिखाच्छेदः तदनन्तरं भवति। शिखाच्छेदं ततो होमम्। शिखां छित्त्वा जुह्यात्। विश्वात् भाषय प्राणशक्ति रूप शिखा व्यापृत्या शिखां छित्त्वा होम भूस्वाहेति शिखां छित्त्वा वर्णो तत्र भूस्वाह इत्यादीनां विनियोगः नास्ति, किन्तु शिखायाः छेदनम् अपेक्षते। मूलेनैव तु योजयेत्। तो एते शिशोः वागीश्वरे गर्भे स्थितस्य शिशोः एतानि संस्काराणि भवन्ति। संयोज्य परमे तत्त्वे संस्थानं तत्र कारयेत्। परमतत्त्वे संयोज्य शिष्यस्य चैतन्यं परमतत्त्वेन योजयित्वा तत्रैव तस्य स्थितिं कुर्यात्। अधिकारार्थम् आचार्ये परापरपदे स्थिते शिवतत्त्वे साधकानां विद्यादीक्षां सदाशिवे पुत्रगे परमे तत्त्वे समयिनी ऐश्वर्ये तथा। अधिकारार्थम् आचार्यत्वं यदि अधिकारिता अन्येषां दीक्षां दातुं ये अधिकारितव्याः ते परापरपदे शिवतत्त्वे तेषां योजनं भवति। साधकानां विद्यातत्त्वपर्यन्तं शुद्धिविद्यापर्यन्तम् एव तेषां शोधनं भवति। ये पुत्रकदीक्षायां सदाशिवतत्त्वपर्यन्तं दीक्षा भवति। पुत्रकः भवति यः मुमुक्षुः सन् अपि यः भोगम् अपि इच्छति, यस्य भोगवासना न प्रशान्ता किन्तु हृदयतः स मोक्षम् इच्छति पुत्रकदीक्षाया कृते तस्य स तु
विद्या सदाशिव तत्त्वपर्यन्तं तस्य दीक्षा भवति। तत्त्वे समयिनी ऐश्वर्ये समयस्य समयदीक्षा भवति, समयदीक्षा मोक्षाय केवलं, तस्य ऐश्वर्ये तथा ईश्वरपदपर्यन्तं तस्य दीक्षा भवति। स्पष्टं? यस्य समयदीक्षा भवति, तन्त्रसारे समयदीक्षा कतिविधः भवति इति अस्माभिः सम्यक् अधीतं। समयदीक्षा ईश्वरेण युज्यते, पुत्रकदीक्षायां परमतत् सदाशिवतत्त्वे युज्यते, और शिवत्वे साधकाः विद्यातत्त्वपर्यन्तं युज्यन्ते। ये अधिकारार्थं परमपदे स्थिते अधिकारार्थं शिवतत्त्वे युज्यते। एवं भवति शिष्यस्य अस्य योजनिका विभागः। संयोज्य परमे तत्त्वे संस्थानं तत्र कारयेत्। एवं उद्देश्यतो दीक्षा कथिता विस्तरो अन्यतः। तो ये दीक्षा विधानम् अत्र अस्मिन् अस्माभिः संक्षेपेण प्रोक्तं। तत्र दीक्षाया बहुविस्तरः वर्तते। यदि आणवी मंत्रादि पूर्वकं या दीक्षा भवति तस्य बहुविस्तारः भवति। विस्तरो अन्यतः नाम स्वच्छन्द तन्त्रादिभ्यः तत् विज्ञेयम्। श्रवणम्। ओम धवलनरिनराजत चंद्रमध्ये निषण्णं करधृतवरपाशं साभयं साङ्कुशं च अमृतवपुषमिन्दु क्षीरवर्णं त्रिनेत्रं प्रणमत सुरपञ्जं मंशुसंवादयन्तं गलदमृतरसार्द्रं चन्द्रवग्न्यर्गनेत्रं स्वकरकलितमुद्रा वेदपाशाक्षमालाम् स्फटिकरजतमुक्ता गौरमीशं नमामि। नारायण। अष्टमी अद्य वर्तते। अष्टमी श्वः वर्तते। अद्य इदानीम् अष्टमी लगति न वा? अस्मिन् समये इदानीं तु सप्तमी वर्तते। सूर्यास्तपर्यन्तं चन्द्रोदये अष्टमी भविष्यति न वा? अद्य 10 घटिकापर्यन्तं सप्तमी आसीत्। अद्य गुरुवासरः शुक्रवासरः। अष्टमी वर्तते। अष्टमी अष्टमी दशवादनपर्यन्तमेव। नारायण। अष्टमी वर्तते। प्रणम्यन्ते। नमामि दिवाकरजी।